आदौ कर्मप्रसङ्गात् कलयति कलुषं मातृकुक्षौ स्थितं माम् विन्मूत्रामेध्यमध्ये क्वथयति नितरां जाठरो जातवेदाः यद्यद्वै तत्र दुःखं व्यतयति नितरां शक्यते केन वक्तुम् क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो। बाल्ये दुःखातिरेको मललुलितवपुः स्तन्यपाने पिपासा नो शक्तश्चेन्द्रियेभ्यो भवगुणजनिता जन्तवो मां तुदन्ति नानारोगादिदुःखाद्धृतनपरवशः शङ्करं न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो। प्रौढोऽहं यौवनस्थो विषयविषधरैः पञ्चभिर्मर्मसन्धौ दष्टो नष्टो विवेकस्तुतधनयुवती स्वादसौख्ये निषन्नः शैवी चिन्ताविहीनं मम हृदयमहो मानगर्वाधिरूढम् क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो। वार्धक्ये चेन्द्रियाणां विगतगतिमतिश्च आधिदैवाधितापैः पापैरोगैर्वियोगैः स्त्वनवसितवपुः प्रौढिहीनं च दीनं मिथ्यामोहाभिलाषैर्भ्रमति मम मनो दूर्झटेर्ध्यानशून्यम् क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो। नो शक्यं स्मार्तकर्म प्रतिपदगहन प्रत्यवायाकुलाख्यम् श्रौते वार्ता कथं मे द्विजकुलविहिते ब्रह्ममार्गे सुसारे नास्ता धर्मे विचारश्रवणमननयोः किन्निधिध्यासितव्यम् क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो। स्नात्वा प्रच्यूषकाले स्नपनविधिविधौ नाहृतं गाङ्गतोऽयम् पूजार्थं वा कदाचित् बहुतरगहनात् अखण्डबिल्वीदलानि नानीता पद्ममाला सरसि विकसिता गन्धपुष्पे त्वदर्धम् क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो। दुग्धैर्मध्वाज्ययुक्तैः दधिसितसहितैः स्नापितं नैव लिङ्गम् नोलिप्तं चन्दनाद्यैः कनकविरचितैः पूजितं न प्रसूनैः धूपैकर्पूरदीपैर्विविधरसयुतैः नैव भक्ष्योपहारैः क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो। नग्नो निस्सङ्गः शुद्धत्रिगुणविरहितो ध्वस्तमोहान्धकारो नासाग्रे न्यस्तदृष्टिर्विदितभवगुणो नैव दृष्टः कदाचिद् उन्मन्यावस्थया त्वां विगतकलिमलं शङ्करं न स्मरामि क्षन्तव्यो मे पराधः शिव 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 भोः श्रीमहादेव शम्भो।
चन्द्रोद्भासितशेखरे स्मरहरे गङ्गाधरे शङ्करे सर्पैर्भूषितकण्ठकर्णविवरे नेत्रोत्थवैश्वानरे दन्तित्वकृतसुन्दराम्बरधरे त्रैलोक्यसारे हरे मोक्षार्थं कुरु चित्तवृत्तिमखिलाम् अन्यैस्तु किं कर्मभिः किं वा नेन धनेन वाजिकरिभिः प्राप्तेन राज्येन किं वा पुत्रकलत्रमित्रपशुभिः देहेन गेहेन किं ज्ञात्वैतत्क्षणभङ्गुरं सपदिरे चाज्यं मनो दूरतः स्वात्मार्थं गुरुवाक्यतो भज भजः श्रीपार्वतीवल्लभाम् आयुर्नश्यति पश्यतां प्रतिदिनं याति क्षयं यौवनं प्रत्यायान्ति गताः पुनर्न दिवसाः कालो जगद्भक्षकः लक्ष्मीस्तोयतरङ्गभङ्गचपला विद्युच्छलं जीवितं तस्मान्मां शरणागतं शरणदत्वं रक्ष रक्षाधुना करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधं विहितमविहितमवा सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो जय जय करुणाब्धे श्रीमहादेव शम्भो हर नमः पार्वतीपतये हर हर महादेव।